ಸ್ನೇಹಿತರೆ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನಾವಿಂದು ಈ ವಿಡಿಯೋದಲ್ಲಿ ವಿನಾಯಕ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ನೀವು ಸಹ ಈ ವಿನಾಯಕ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯನ್ನು ದಿನ ಹೇಳಿಕೊಂಡರೆ ತುಂಬ ಒಳ್ಳೆಯದಾಗುತ್ತದೆ ಈ ವಿಡಿಯೋನ ಸ್ಕಿಪ್ ಮಾಡಿದಿರ ದಯವಿಟ್ಟು ಕೊನೆಯವರೆಗೂ ನೋಡಿ ಓಂ ವಿನಾಯಕಾಯ ನಮಃ ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ गणेश्वराय नमः ॐ स्कन्दाग्रजाय नमः ॐ अव्ययाय नमः ॐ पूताय नमः ॐ दक्षाध्यक्षाय नमः ॐ द्विजप्रियाय नमः ॐ अग्निगर्वच्छिदे नमः ॐ इन्द्रश्रीप्रदाय नमः ॐ वाणीबलप्रदाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ शर्वतनयाय नमः ॐ सर्वप्रियाय नमः ॐ सर्वात्मकाय नमः ॐ सृष्टिकर्त्रे नमः ॐ देवानीकार्चिताय नमः ॐ शिवाय नमः ॐ शुद्धाय नमः ॐ बुद्धिप्रियाय नमः ॐ शान्ताय नमः ॐ ब्रह्मचारिणे नमः ॐ गजाननाय नमः ॐ द्वैमातुराय नमः ॐ मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशकाय नमः ॐ एकदन्ताय नमः ॐ चतुर्बाहवे नमः ॐ शक्तिसंयुताय नमः ॐ चतुराय नमः ॐ लम्बोदराय नमः ॐ शूर्पकर्णाय नमः ॐ ॐरम्बाय नमः ॐ ब्रह्मवित्तमाय नमः ॐ कालाय नमः ॐ ग्रहपतये नमः ॐ कामिने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ पाशाङ्कुशधराय नमः ॐ चण्डाय नमः ॐ गुणातीताय नमः ॐ निरञ्जनाय नमः ॐ अकल्मषाय नमः ॐ स्वयं स्वयंसिद्धार्चितप्पदाय नमः ॐ बीजपूरकाय नमः ॐ अव्यक्ताय नमः ॐ गदिने नमः ॐ वरदाय नमः ॐ शाश्वताय नमः ॐ कृतिने नमः ॐ विद्वत्प्रियाय नमः ॐ वीतभयाय नमः ॐ चक्रिणे नमः ॐ इक्षुचापधृते नमः ॐ अब्जोत्पलकराय नमः ॐ श्रीदाय नमः ॐ श्रीहेतवे नमः ॐ स्तुतिहर्षिताय नमः ॐ कुलाद्रिभृते नमः ॐ जटिने नमः ॐ चन्द्रचूडाय नमः ॐ अमरेश्वराय नमः ॐ नागयज्ञोपवीतिने नमः ॐ श्रीकण्ठाय नमः ॐ रामाचितप्पदाय नमः ॐ रतिने नमः ॐ स्थूलकण्ठाय नमः ॐ त्रैकर्त्रे नमः ॐ सामघोषप्रियाय नमः ॐ पुरुषोत्तमाय नमः ॐ स्थूलतुण्डाय नमः ॐ अग्रगण्याय नमः ॐ ग्रामण्ये नमः ॐ गणपाय नमः ॐ स्थिराय नमः ॐ वृद्धाय नमः ॐ सुभगाय नमः ॐ शूराय नमः ॐ वागीशाय नमः ॐ सिद्धिदाय नमः ॐ दूर्वापिल्वप्रियाय नमः ॐ कान्ताय नमः ॐ पापहारिणे नमः ॐ कृतागमाय नमः ॐ समाहिताय नमः ॐ वक्रतुण्डाय नमः ॐ श्रीप्रदाय नमः ॐ सौम्याय नमः ॐ भक्तकाङ्क्षितदाय नमः ॐ अच्युताय नमः ॐ केवलाय नमः ॐ सिद्धाय नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ ज्ञानिने नमः ॐ मायायुक्ताय नमः ॐ दान्ताय नमः ॐ ब्रह्मिष्ठाय नमः ॐ भयवर्जिताय नमः ॐ प्रमत्तैत्यभयदाय नमः ఓం వ్యక్తమూర్త నమ అమూర్తకాయ నమ పార్వతీశంకరూత్సంగోత్సవలాలనాయ నమ సమస్త జగదాధారాయ నమ వరమూషక వాహనాయ నమ ఋష్టస్య నమ ప్రసన్నాత్మనే నమ ఓం సర్వసిద్ధిప్రదాయకాయ నమ్ ಇತಿ ಶ್ರೀ ವಿನಾಯಕ ಶತನಾಮಾವಳಿ ಸಂಪೂರ್ಣ ಸ್ನೇಹಿತರೆ ಈ ನನ್ನ ವಿಡಿಯೋ ನಿಮಗೆಲ್ಲ ಇಷ್ಟವಾಗಿದೆ ಎಂದು ನಾನು ಭಾವಿಸುತ್ತೇನೆ ಇಷ್ಟವಾಗಿದ್ದರೆ ದಯವಿಟ್ಟು ಲೈಕ್ ಮಾಡಿ ನಿಮ್ಮ ಫ್ರೆಂಡ್ಸ್ ಹಾಗೂ ಫ್ಯಾಮಿಲಿ ಜೊತೆ ಶೇರ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ ನೀವಿನ್ನೂ ನನ್ನ ಚಾನಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗದಿದ್ದರೆ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ ಹಾಗೆ ವೆಲ್ಲೈಕೋನ್ನ ಕ್ಲಿಕ್ ಮಾಡಿ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು